जया प्रभानामे सर्वत्रिकस्य लक्ष्मी ऋषिनामनेस्य अश्वन्तनामनेस्य दौलमनान्तबान्धवानां श्रीमानस्य एवं गोत्रोद्भवस्य वण्डिकोमलगोत्रोद्भवस्य जनानामनेस्य अजरत्तैनामनेस्य साधर्मकाम्यायाः विजयमानाम्ने समुद्रकस्य लक्ष्मीदेवी नाम्ने अखिलानाम्ने सह कुटुम्बानां सबान्धवानां कोमलगोत्रोद्भवस्य जनानामनेस्य वेङ्कटेश्वरनामनेस्य साधर्मकाम्यायाः धनम्मा नाम्ने समुद्रकस्य लक्ष्मी शरण्या नाम्ने श्राव्या नाम्ने सह कुटुम्बानां सबान्धवानां वण्डिकोमलगोत्रोद्भवस्य रमणे नाम्नेस्य साधर्मकाम्यायाः विजयमा नाम्ने समुद्रकस्य कविता नाम्ने कार्तिक नाम्नेस्य सह कुटुम्बानां सबान्धवानां कोमलगोत्रोद्भवस्य नाम्नेस्य कोण्डै नाम्नेस्य चन्नक्का नाम्ने कोंडलराव नामनेस्य हरिता नाम्ने शिवप्रिया नाम्ने सह कुटुम्बानां सबान्धवानां मम अस्माकं सह कुटुम्बानां सबान्धवानां सर्वेषां क्षेम स्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्धि सिद्ध्यर्थं धर्म अर्थ काम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं पुत्र पौत्राभिवृद्ध्यर्थं इष्ट काम्यार्थ सिद्ध्यर्थं चिन्तित मनोरथ फल सिद्ध्यर्थं जन्म भ्यासात् जन्म प्रभृति एतक्षण पर्यन्तं मध्ये संभावितानां सर्व अरिष्ट निवारण पूर्वक सर्व संपद समृद्ध्यर्थं वेद सांप्रदाय अभिवृद्धि सिद्ध्यर्थं सकल लोक कल्याणार्थं सर्वे जनाः सुखिनो भवार्थं मम शबरिमल यात्रा परिपूर्णता सिद्ध्यर्थं श्री हरिहरपुत्र धर्मशास्त्र दर्शन बल सिद्ध्यर्थं समस्त मंगल अवाप्यर्थं सर्व उपद्रव शान्त्यर्थं समस्त ग्रह दोष निवारणार्थं मकर मंडल विषु दर्शनार्थं अस्माभिः सम अनुष्ठितानां ब्रह्मचर्यादि व्रत उपवास पूजा भजन यात्रा नदीनां संपूर्ण सांगबल सिद्ध्यर्थं मार्ग मध्ये संभाव्य मान सकल हिंसोपद्रव भीति निवृत्ति पूर्वक चिंतित मनोरथ फल अवाप्यर्थं श्री धर्मशास्त्रुः चरणार विंदयोः शबरगिरीश सन्निधौ सत्यधर्म पर्यवेक्षेण मध्ये स्थिताः अष्टादश सोपान अधिष्ठान देवता मुद्दिश्य शबरगिरीश सन्निधौ सत्यधर्म परिवेक्षेण मध्ये स्थिताः अष्टादश सोपान अधिष्ठान देवता प्रीत्यर्थं संभवद्भिः द्रव्यैः संभवद्भिः पुष्पैः संभवद्भिः उपचारैः संभवता नियमेनेन संभवित विधानेन संभवित प्रकारेण संभवित मंत्रैः यावत् शक्ति ध्यान आवाहनादि षोडश उपचार पूजां च करिष्यमाणः तदंग कलश आराधनं करिष्ये श्री हरिहरपुत्र अय्यप्प स्वामी देवता पूजां च करिष्यमाणः तदादौ श्री सुब्रह्मण्येश्वर स्वामी देवता पूजां च करिष्यमाणः आदौ निर्विघ्नेन परिसम अवाप्यर्थं प्रथमतः श्री महागणपति पूजां च करिष्यमाणः श्री हरिहरपुत्र अय्यप्प स्वामी देवता अष्टादश सोपान अधिष्ठित देवता आवाहन पूजां च करिष्यमाणः इति मम संकल्प्य అందరూ కూడా అక్షంతలు తీసుకొని నమస్కారం చేసుకొని అక్కడ ఉన్నటువంటి వినాయకుడి మీద నమస్కారం చేసుకొని వేసేయండి. అన్ని కృతజ్ఞతలు తీసుకొని నమస్కారం చేసుకొని
నమస్కారం చేసుకోండి. కలసి స్వామి పంచామృతం ఎవరైనా పనులు కట్ చేస్తున్నారా? అవి రెడీ చేయండి. పంచామృతానికి రెడీ చేసుకోండి. కలశే గంధ పుష్పాక్షరైరభ్యశ్చ కలశోదకేన హస్తన్నిరాయ కలశస్తంకే విష్ణుకండేరద్రస్మాసకాహమూలే తత్ర స్తుతో బ్రహ్మా మధ్యమా త్రిగుణాసృతాః కుక్షౌదజాకరా సర్వే రత్నదీపావసుందరార్పే దౌదయజుర్వేద సామవేదోప్యధర్మణః అంగైస్త సీతా సర్వే కల్పాంబుజమాకృతాః కలశే దాది పవిత్రే కలశిత్వదే ఉద్ధైర్యేషు వందనే ఆభవాయ కుంజరమమిశ్వా బోధాన్యాప ప్రాణావాప పద్వా భోణవాప మృతవాప సమ్రాడాప పరాడాపశ్చందాగశ్చ భోజో దేగశ్చ భోయ యోగశ్చ భద్రత్యమా భద్రమా దేవదా భవద్భవత్సవనా భవ గంగే దీపనే దేవ గోదావరి జలసదే నర్మదే నందకావేరే జలేస్మిన్ సన్నిధిం కరు కావేరీ రంగభద్రాజాక్షమే యాతి గోదమి భాగీరథే జవిజ్ఞాల పంచగంగా ప్రకీర్తితాః కలశోదకేన జలం పూజా ద్రవ్యాన్ని సంప్రోక్ష దేవం సంప్రోక్ష ఆత్మానం చ సంప్రోక్ష ఆత్మానం చ సంప్రోక్ష. మీ అందరూ మీరు చదువుకోండి. अपवित्र पवित्र वा सर्वावस्थांगलोपवास्परे पुंडरीकाक्षभ्यन्तरश्री पुंडरीकाक्ष पुंडरीकाक्ष पुंडरीकाक्षाय नमः. असुनीदे पुनरस्मात् चक्षुप्राणविहनादे हिमकं योगपश्येम सूर्यमक्षरं दं नमदे मृयान स्वस्ति अमृतं मयि प्राणः मगमाप प्राणाने वैदास्तानमुपक्वैदे स्वामी सर्वजगन्नाथाय वत्पूजा अवधानकं तावत्त्वं प्रीतिभावेन हृदयेष्णं धनलिं गुरु श्रीमन्महागणाधिपतये नमः. ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं प्रकल्पयामि सुवर्णनवरतकलदेवं समर्पयामि श्रीमन्महागणाधिपतये नमः. हस्तयोः अर्घ्यमर्घ्यं समर्पयामि श्रीमन्महागणाधिपतये नमः. पादयोः पाद्यं वाद्यं समर्पयामि श्रीमन्महागणाधिपतये नमः. मुखे शुद्धाचमनीयं समर्पयामि श्रीमन्महागणाधिपतये नमः. स्तवयामि अभवहिष्ठामय अभवस्थानभोग्यदधात्र महेरणाय चक्रुरे योगशिवतमोरजस्तस्य भार्यदेयनः वृषतीर्वमात्रः तस्मारङ्गमामभोयसक्षयाय जन्मदाम् आभोजनयदाजनः श्रीमन्महागणाधिपतये नमः. स्तवयामि शाणानन्तरे शुद्धाचमनीयं समर्पयामि अभिवस्त्राजवस्त्रान्यजाविदेन सुतकाः पूजमानः अभिचन्द्राभृतमेन हिरण्याभ्यस्वानध्रो देव सोम श्रीमहागणाधिपतये नमः. वस्त्रयुग्मार्थमक्षतां समर्पयामि यज्ञोपवीदम्बरं पवित्रं प्रजापतेश्च सहजं प्रस्तादु आयुष्यमग्रं बलमञ्जय ब्रह्मेज्ञोपवीदं बलमस्तितेजः श्रीमहागणाधिपतये नमः. यज्ञोपवीदार्थमक्षतां समर्पयामि गन्धद्वारान्तरादर्यां नित्यपुष्टाङ्करेजने ईश्वरीकं सर्वभूतानां दाम्योपक्वयेन्द्रियं श्रीमहागणाधिपतये नमः. दिव्यश्रीचन्दनं समर्पयामि आयाने देवराजने दुर्वारोहन्त पुष्पणेः प्रदाश्चपुण्डरीकानि समुद्रस्य गृहाय अलङ्करणार्थम् आभरणार्थमक्षतां पुष्पान् समर्पयामि पुष्पैः पूजयामि श्रीमहागणाधिपतये नमः. गं गणपतये नमः అనుకుంటూ ఉండండి. गं गणपतये नमः అనుకుంటూ వేసుకోండి. ఓం సముఖాయ నమః ఓం ఏకదంతాయ నమః ఓం కపిలాయ నమః ఓం గజకర్ణికాయ నమః ఓం లంబోదరాయ నమః ఓం వికటాయ నమః ఓం విఘ్నరాజాయ నమః ఓం ధూమకేతవే నమః ఓం గణాధ్యక్షాయ నమః ఓం బాలచంద్రాయ నమః ఓం గజారుణాయ నమః ఓం వక్రతుండాయ నమః ఓం శూర్పకర్ణాయ నమః ఓం హేరంబాయ నమః ఓం స్కందపూర్వజాయ నమః ఓం సర్వసిద్ధిప్రదాయకాయ నమః ఓం కుమారకర్మే నమః పార్వతీపుత్రాయ నమః ఈశపుత్రాయ నమః అయ్యప్ప సోదరాయ నమః క్షుప్రగణపతయే నమః దొండి గణపతయే నమః నాట్య గణపతయే నమః हरिद्रा गणपतये नमः श्वेतार्क गणपतये नमः लंबोदर गणपतये नमः ओम एकदंत गणपतये नमः लक्ष्मी गणपतये नमः रुद्रमोदर गणपतये नमः श्रीमन्महागणाधिपतये नमः नानाविध परिमल पत्र पुष्पाक्षतां समर्पयामि धूपमाग्रापयामि वनस्पतिर्भवेर्दिवे नानागन्धे सुगन्धिः आग्नेय सर्वदेवानां धूपोऽयं प्रदोक्यतां धूपमाग्रापयामि साक्षात् प्रत्यक्षदीपं गन्धर्व्यामि धूपदीपानन्तरे शुद्धाचमनीयं समर्पयामि. श्रीमन्महागणाधिपतये नमः. नारिकेलफलं निवेदयामि कदलीफलं निवेदयामि श्रीमन्महागणाधिपतये नमः. प्रोक्षाप्रतिज्ञासाद्यादहना प्रवना दोषणादहना प्रवणा कृत्वा
देवश्चन्द्राजुद प्रश्वेश्विनोर्बाहुभ्यां पूष्णोस्ताभ्यां प्रतिगृह्णात् अतञ्चा सत्यद्रव्येन प्रतिष्ठामि अमृतमस्तु अमृतमस्तुमते स्वाहा श्रीमन्महागणाधिपतये नमः वाणाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा उद्गमानाय स्वाहा ओम ब्रह्मणे स्वाहा मध्ये मध्ये वाणियं समर्पयामि उत्तराभोजनमस्तु प्रक्षालनं पादौ प्रक्षालनं मुख प्रक्षालनं शुद्धानुमयं समर्पयामि ओम हिरण्यमदव्योधानेति यगदा ब्रह्मणमुपहरति यगदैवयमानाय तेजोदधाति श्रीमन्महागणाधिपतये नमः आनन्दमङ्गलनीराजनं दर्शयामि रक्षां धारयामि नमस्करोमि जय गणेश महाराज के जय समगस्त्य गंगचागविलाकर्णिकः लंबोदृष्टमोदाग्नराजोगनादिभा धूमकेतुर्गण अध्यक्ष पालचन्द्रोपचारणः वक्रगण्डेश्वर भगं नवहेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यप्रयक्षणयादभे विद्यारम्भे विवाहे दाप्रवेशे गङ्गवेदः सङ्ग्रामे धर्मकार्ये च विघ्नस्तस्यनाय नमो भ्रातपतये नमो गणपतये नमो प्रमदपतये नमस्ते तुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीमन्तमूर्तये नमो नमः विकटोत्कट सुन्दरदन्तिमुखं भुजगेन्द्रनुदर्पगदाभरणं गजनील गजेन्द्र गणाधिपतिं प्रणतोऽस्मि विनायकात्ममुखं गणपति सुन्दरगैर्यं प्रसरति गणपति यज्ञसमानं भव भव गणपति पद्मशरीरं जय जय गणपति दिव्य नमस्ते जयमुखवक्त्रं गिरिजापुत्रं गणगुणमित्रं गणपतिवेषप्रियं करधुधवरजं कङ्कणपाणिं कबलितपद्मरतिं सुरपतिवर्ग्यं सुन्दरनृत्यं सुरजितमणिमकुटं प्रकटितदेवं प्रणमतदालं षड्गिरितालमिदं तत्तच्छड्गिरितालमिदं तत्तच्छड्गिरितालमिदं लम्बोदरवरकुञ्जासुरकुलकुङ्कुमवर्णधरं श्वेतशृङ्गं बोधगहस्तं प्रीतिसमनसबलं नयनत्रयवरनागविभूषितनाना गणपतिनं तत्तद्दाना गणपतिनं तत्तद्दाना गणपतिनं श्रीमन्महागणाधिपतये नमः वैलोक्यसुवर्णमन्त्रपुष्पाक्षरान् समर्पयामि चन्द्रमोच्छादयामि चामराभ्यां वेदयामृत्यं दर्शयामि गीतं श्रावयामि वाद्यं गापयामि आप्तोलिकानारोहयामि अश्वानारोहयामि गजानारोहयामि मूषिकानारोहयामि समस्त राजोपचार भक्तोपचार मंत्रोपचार तंत्रोपचार देव्योपचार शास्त्रोपचार सकलोपचार पूजा समर्पयामि यस्य स्मृत्याजनामो ज्ञानव पूजा क्रियाद्यो न्यूनं संपूर्णिदामि सत्या मन्त्रो नमस्तुतं क्रियाहीनं भक्तिहीनं गणाधिपा यत्पूजितं मया देव परिपूर्णं तदस्तु मे अणया ध्यानावाहन चौर्योपचार भगवान् दर्वात्मः श्रीमन्महागणाधिपतये नमः चौर्योपचार पूजार्थं सुप्रीता सुप्रतिनामदावन्द उत्तरे सर्वकर्मण्य विघ्नवस्तु उत्तरहोत्तराहारः नमः विवृद्धिरस्तु यज्ञैरयज्ञमिन् सहस्रपरमादेवी सर्वमूलाधताङ्कुला सर्वं हरतमे पापं दुर्वादस्वप्नराधिपे श्रीमन्महागणाधिपतये नमः यज्ञैरयज्ञमिदं देवाः दानि धर्माणि प्रथमान्यासुन्द ते हनाकं महिमानस्य वृन्दये प्रपूर्वे कार्या सन्ति देवाः श्रीमन्महागणाधिपतये नमः हैरास्त्रामुद्वासयामि शोभनार्थे क्षेमाय पुनरा आगमनाय च ओम इमं मे वनस्पति होमज्ञानमया तामवस्तिराजके ओम भूर्भुवस्वः वर्णमावाहयामि स्थापयामि पूजयामि ओम वास्तोस्पदयामि अस्मान् वा वेदोऽहमेवोपमानः यत्ते महे प्रतिदिनो यस्वसमे यत्तेवदेशुद्रे ओम भूर्भुवस्वः वर्णमावाहयामि स्थापयामि पूजयामि ओम ब्रह्मणि ज्ञानप्रदं प्रस्तापिधीमदसुरतो वेणावः समुद्यापमाचरितादलचयोनमदस्तैवः ओम भूर्भुवस्वः ब्रह्माण्डमावाहयामि स्थापयामि पूजयामि वर्णवास्तु ब्रह्मणेमः लम्पवेदत्वात्मने नन्दं समर्पयामि हम आकाशदत्वात्मने पुष्पं परिकल्पयामि यं वायुदत्वात्मने धूपं परिकल्पयामि रं अग्निस्तत्वात्मने दीपं परिकल्पयामि वं अमृतदत्वात्मने पदोपहारां निवेदयामि सं सर्वदत्वात्मने सर्वोपचारपूजां समर्पयामि ओम पुण्याहं दीर्घमायुरस्तु
धमायुरस्तु शिवावसन्तु सौमनस्य मस्तु अक्षतं जारिष्टं जास्तु ओम पुण्यहं दीर्घमायुरस्तु शिवावसन्तु सौमनस्य मस्तु अक्षतं जारिष्टं जास्तु ओम पुण्यहं दीर्घमायुरस्तु शिवावसन्तु सौमनस्य मस्तु अक्षतं जारिष्टं जास्तु अक्षत प्राप्तद प्रेमेधासो अक्षत अक्षं तुपुत्रगापुद प्रणदृष्टाक्षत अक्षत पान्त गन्धद्वारान्तरादर्शां नित्यपुष्टाङ्गरेतरे ईश्वरिकं धर्मभूतानां जामिहावक्वयेस्यं गन्धा पान्तो आयाने देवराजने दुर्वारोहन्तु स्प्रेः उदाष्टमन्दरे गालसमुद्रस्य गृहाय अलङ्करणार्थं पुष्पाणि मान्तो सौमङ्गल्यं जास्तु स्वस्त्रैः बहुदेयं जास्तु यकृत्वा सर्ववेदयज्ञक्रियाकरणं भास्वासोमना प्रवर्तन्ते तमोहमोङ्कारमालिं कृत्वा भवद्भिरलग्नादः पुण्यं पुण्यामादयिष्ये वाचदा भद्रं कर्णे विश्वयामदेवाः भद्रं पश्येमात्रवैजयग्राः श्रेरङ्गे श्रद्धवान्दस्तनोभिः यसेमदेवनिन्दराजो तस्य नैन्द्राभ्यसवाः स्वस्तिन पूजा विश्ववेदाः स्वस्तिनस्ताक्षो अरिष्टदेवेः स्वस्तिन अब्रहत्पदध्वजाजो अष्टौ देवाः सौम्यासः तुलस्नो देवीरविराष्ट्रविष्टाः ते एकनकान्तरजप्रदत्ताज संवत्सरेण मदगो स्वस्ति చెప్పండి మహ్యం సహ కుటుంబాయ శుద్ధి వృద్ధి అభ్యుదయ కర్మణి మహా జనాన నమస్ కుర్బానాయ అపేక్ష మానాయ ఆయుష్పదే స్వస్తి భవంతు భ్రమంతు ఆయుష్పదే స్వస్తి బుద్ధ్యాస్మహవ్యేన వదో వదత్యా మిత్రం దేవం మిత్రదేయతాస్తు అనురాధానమినా వర్ధయంతః శరదేవేవ శరదస్తవీరాః అదః శాంతిరస్తు तुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु स्वास्थ्यसमङ्गलमस्तु पुत्रसमृद्धिरस्तु वेदसमृद्धिरस्तु शास्त्रसमृद्धिरस्तु गृहेधनधान्यसमृद्धिरस्तु इष्टसम्पदस्तु ऐशान्याम्बभिद्यसे अरिष्टानिरसनमस्तु यत्कामं तत्प्राप्तिरस्तु यच्छेयस्तमस्तु प्राच्यां देवास्पयो माद्यन्त दक्षिणायां स्मरणाः पितरो माद्यन्त प्रतीक्षां शापोदिरो स्पदयो माद्यन्त ऊर्ध्वायां यज्ञसंवत्सरो यज्ञपितरो माद्यन्त अतो धराधरे भ्यो माद्यन्तं ते देव्यो ब्राह्मणेभ्यो नानागोत्रेभ्यो नमानामेभ्यः श्री लक्ष्मीनारायण महेश्वरादित्यानुग्रह प्रेत्यन्तं श्री लक्ष्मीनारायण महेश्वरादित्यानुग्रह मनसोत्साह हिरण्यलभ्यं संप्रदतेन मम ओम येन देवा पवित्रेण आत्मानं प्रदयतरा तेन राष्ट्रधारेण आवमान्यपणन्दम प्राजापत्यं पवित्रं सदोध्यामगं हिरण्मयो तेन ब्रह्मविदोऽयं बोधं ब्रह्ममणिमहे इन्द्रस्वनेभिः सहमावनाद सोमस्वचारण समेच्छा नमो राजा प्रभुणाभिप्रादम जातवेदा महोदयं व्यापुनातु तत्सयोरावृणेमहे कारुण्यज्ञाय कारुण्यज्ञमदये दैवे स्वस्तिरस्पुनः स्वस्तिर्नानुदेव्यः ऊर्ध्वञ्जिगातवेदनं षण्णास्तुत्यपदे शङ्करुत्पदे ॐ शान्ति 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 पूजाश्रवेलाः स्वस्तिरस्ताक्षोरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः तत्वाग्रे पुष्पं वर्गयामि यं वायु तत्वाग्रे धूपं वर्गयामि नमः तत्वाग्रे दीपं महाराज तत्वाग्रे पुष्पं वर्गयामि यं वायु तत्वाग्रे धूपं वर्गयामि नमः तत्वाग्रे दीपं वर्गयामि वमं तत्वाग्रे भगवान् निवेदयामि संदर्भ तत्वाग्रे सर्वं यापूजां समर्पयामि मूला तृतीय शोभादिष्टाने महाब्रह्मा विष्णुमहेश्वर स्वरूप त्रिमूर्त्यात्मक श्री हरिरुद्राय नमः लंबोदरत्वाग्रे नमोदप्यामि महागाढतत्वाग्रे सुमरेगल्पयामि यमायुतत्वाग्रे धूपमरेगल्पयामि नमस्तत्वाग्रे दीपं मरेगल्पयामि वममतत्वाग्रे भगवान् निवेदयामि चतुर्दशो नारायण द्रविड़ चतुर्दशो वादिष्ठादेवताय नमः चतुर्मुख ब्रह्मा स्वरूप श्री हरिर्वक्रमावाहयामि नमस्तत्वाग्रे नमोदप्यामि महागाढतत्वाग्रे पुष्पं मरेगल्पयामि यमायुतत्वाग्रे धूपं मरेगल्पयामि नमस्तत्वाग्रे दीपं मरेगल्पयामि वममतत्वाग्रे भगवान् निवेदयामि नमस्तत्वाग्रे सर्वोपचारपूजा समर्पयामि पंचसोपाधिष्ठानदेवताय नमः अंजाम दुर्बड़ी पंचसोपाधिष्ठानदेवताय नमः सत्यो जागादि पंचब्रह्म स्वरूप श्री हरिर्वत्राय नमः लंबद्वे दत्ताग्रे गन्धं समर्पयामि महागाज दत्ताग्रे पुष्पं मरेगल्पयामि यं वायु दत्ताग्रे धूपं मरेगल्पयामि नमः तत्वाग्रे दीपं मरेगल्पयामि ओम अमृत दत्ताग्रे गोवाहरं निवेदयामि आराम दुर्बड़ी षष्ठम सोपाधिष्ठानदेवताय नमः षण्मुख स्वरूप श्री हरिर्वत्राय नमः लंबद्वे दत्ताग्रे गन्धं समर्पयामि महागाज दत्ताग्रे पुष्पं मरेगल्पयामि यं वायु दत्ताग्रे धूपं मरेगल्पयामि नमः तत्वाग्रे दीपं मरेगल्पयामि ओम अमृत दत्ताग्रे गोवाहरं लंबद्वे दत्ताग्रे गन्धं समर्पयामि महागाज दत्ताग्रे पुष्पं मरेगल्पयामि यं वायु दत्ताग्रे धूपं मरेगल्पयामि
प्रणमस्वाकले दीपं परिकल्पयामि मम महाराम निवेदयामि नमः सर्वाभ्यापूजां समर्पयामि पत्तां यपरि दशमस्वापादिष्ठानदेवताय नमः दशावतारस्वरूप श्री हरेरुद्राय नमः मम वेदत्वाग्ने नमः समर्पयामि हमागादित्वाग्ने पूजां समर्पयामि पंचजां यपरि पंचदशस्वापादिष्ठानदेवताय नमः पंचदशीनन्दस्वरूप श्री हरेरुद्राय नमः मम वेदत्वाग्ने नमः समर्पयामि हमागादित्वाग्ने पूजां समर्पयामि यंगादित्वाग्ने धूपं परिकल्पयामि भक्तिस्तत्वाग्ने दीपं परिकल्पयामि